येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। इदानीं अधिकारप्रकरणे द्व्यञ् मगध कलिंग सूरमसादन् इति सूत्रम्। एवं सूत्रमस्ति। द्व्यञ् मगध कलिंग सूरमसादन् पूर्वोक्तप्रकारेण इदानीम् अपत्यप्रकरणं चलति। तत्र राजन्योऽपि अर्थः अस्ति। तत्र अस्ति पदच्छेदं कुर्मः। द्व्यच्छ मगध कलिंग सूरमसाद् इति एकं पदम्। द्व्यच् मगध कलिंग सूरमसात् अण् इति द्विपदं सूत्रम्। द्व्यच् मगध कलिंग सूरमसाद् अण् इति द्व्यच्छम् इत्युक्ते अच् द्वयम् यस्मिन् अस्ति तादृश शब्दाः द्व्यच्। यदा उदाहरणं तत्र अङ्गः वङ्गः सौख्यः इत्यादि शब्दाः द्व्यच्। तत्र स्वरद्वयं भवति तादृश शब्दाः। अनन्तरं मगध कलिंग सूरमसः इति शब्दः। मगध कलिंग सूरमसः इत्यादि शब्द सूरमस इति प्रातिपदिकेभ्यः किं भवति इति अञः अपवादः इति उक्तम्। तत्र अत्र विधेयांशः कः? अत्र पश्यतु अण् विधेयांशः सूत्रे अस्ति। अण् विधायकं सूत्रम्, अण् प्रत्यय विधायकं सूत्रम्। अञः अपवादः, अतो अञ् इति अञः अपवादः एषः। सामान्यतः अत्र ये शब्दाः दृश्यन्ते सामान्यतः ते सर्वे एतादृशः। तत्र जनपदशब्दादिति विहितस्य अञः अपवाद इत्यर्थः। जनपदात् क्षत्रियाद् अन्य जनपदात् क्षत्रियाद् अन्य इति सूत्रेण विहितस्य अञः अपवादः एषः। तर्हि अत्रापि जनपदशब्दात् क्षत्रियाद् इति अनुवर्तते। तस्य आपत्यम् इति अधिकारः। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते सर्वे अधिकाराः। तर्हि आहत्य सूत्रार्थः एवं भवति। द्व्यच् मगध कलिंग सूरमस प्रातिपदिकेभ्यः अर्थात क्षत्रियवाची जनपदवाची द्व्यच्च मगध कलिंग सूरमस इति प्रातिपदिकेभ्यः किं भवति? प्रातिपदिकेभ्यः अपत्यार्थे अण् प्रत्ययः भवति इति सूत्रार्थः। तत्र द्व्यच् इति एक ग्रूप् अस्ति। द्व्यच् इति तद्विहाय त्रयः शब्दाः दत्ताः। मगधः कलिङ्गः सूरमसः इति। तर्हि एकैकम् उदाहरणं द्व्यच् इत्यस्य कृते उदाहरणत्रयं दत्तं। तत्र आङ्गः वाङ्गः सौह्यः इति। सौह्य इति अस्ति खलु, अथवा सौह्म इति अस्ति वा? न दृश्यते। सौह्यः एव। सौह्यः
सुह्यदेशः अस्ति सुह्यदेशः अस्तु तर्हि तत्र प्रथमं पश्यामः प्रथमम् उदाहरणमस्ति अङ्गः अङ्गः इति उदाहरणम् अङ्गः इत्यस्य कथं भवति अङ्गानां राजा तत्र एतदपि उक्तं तत्र एतदपि राजन्यप्येवम् इति उक्तं राजनी अपि एवम् इति राजनी अपि एवम् इति उक्तम् इत्युक्ते तत्र क्षत्रियवाची अर्थेपि एतद् भवति तर्हि तत्र अङ्गानां राजा अपत्यम् इति अङ्गशब्दात् अनेन सूत्रेण अण् प्रत्ययः अत्र प्रक्रिया तु सरला अण् प्रत्यय प्रक्रिया तु किमपि वक्तव्यं नास्ति अङ्गशब्दात् नकारस्य संज्ञा आङ्ग इति शब्दः निष्पद्यते आदिवृत्ति इत्यादिकं आङ्ग इति शब्दः निष्पद्यते प्रक्रिया तु सरला अस्ति भवन्तः जानन्ति अङ्ग अण् आदिवृद्धि आङ्ग अङ्ग अ यस्यति चेत् अकारलोपः अङ्ग अ अङ्ग वाङ्गः इति अस्ति वाङ्ग इति किमस्ति वङ्गदेशः बङ्गाल् वङ्गदेशः वङ्गदेशस्य राजा अथवा तस्य अपत्यम् इत्यर्थे किं भवति वङ्गानां राजा अपत्यं वा इत्यर्थे वाङ्गः इति शब्दः सुख्यदेशस्य सुख्यानां राजा अपत्यं वा इत्यर्थे सौख्यः आदिवृत्ति सौख्यः इति भवति तदनन्तरं मगधः मगधानां राजा अपत्यम् इत्यर्थे किं भवति मागधः इति आदिवृत्ति भवति मागध मगध मागध भवति मागध अ मागध इति भवति मागध अग्रिम उदाहरणं कालिङ्गः कलिङ्ग ओडिसा कलिङ्ग इति अस्ति कलिङ्ग इति कलिङ्गानां राजा अपत्यं वा इति कालिङ्ग इति भवति पुनः सौरमसः इति सूरमसः इति असमप्रान्ते अस्ति सूरमस् सूरमा इति असमप्रान्ते एका नदी अस्ति तस्य समीपप्रदेशः सूरमस इति सौरमस इति तर्हि सूरमसानां राजा अपत्यं वा इत्यर्थे सूरमसानां राजा अपत्यं वा इत्यर्थे आदिवृद्धि सौरमस इति सूरमस अण्ण नकारलोपे आदिवृद्धि सौरमस अ यस्यति चेत् अकारलोप सौरमस इति रूपं भवति जनपदशब्दादिविहितस्य अन्यः अपवाद इत्यर्थः तत्र पुनः किमुक्ति द्विजः इति उदाह्रियते इति शेषः अङ्गवङ्गसुखे इत्येते द्विजः देशक्षत्रियवाचिनः अङ्गस्यापत्यमिति विग्रहः एव तस्य राजन्यपि एवमेवमिति तस्य राजन्यपि एवमिति अङ्गादिदेशस्य राजा इति विग्रहः भवति इति एवम् अस्ति तावत् पर्यन्तम् अत्र अङ्गादि तत् मया उक्तम् अङ्गानां राजा कलिङ्गानां राजा इत्यादि अपि अर्थः तत्र भवितुमर्हति इति उक्तम् पुनः अग्रिमं सूत्रं एतत् समाप्तम् अग्रिमं सूत्रं प्रति गच्छामः वृद्धेत् कोसलाजादान्यङ् इति सूत्रम् वृद्धेत् कोसलाजादान्यङ् ञङ् इति प्रत्ययः ञङ् द्विशताधिकप्रत्ययाः भवन्ति अत्र तद्धितप्रकरणे द्विशतपर्यन्तं प्रत्ययाः भवन्ति भिन्न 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 तत्र किमस्ति भिन्न भिन्न अर्थे
अन्नेव कतिवारं भवति भिन्न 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 अर्थे अण् कतिवारं भवति तर्हि पश्यतु वृद्धेत् कोसलाजादान्यङ् इति सूत्रं पदद्वयं वृद्धेत् कोसलाजादात् इति एकं पदं ञङ् इति एकं पदं विधेयांशः ञङ् ञङ् प्रत्ययः ञङ् प्रत्यये तु ङकारः इत् भवति ञकारः अपि इत् भवति तर्हि अवशिष्यते य य इति अवशिष्यते अन्य अनुबन्धलोपे य इति अवशिष्यते ञङ् जनपदात् क्षत्रियात् इति अनुवर्तते जनपदात् क्षत्रियात् इति अनुवर्तते जनपद क्षत्रियोभयवाचकात् वृद्धसप्ञकात् इदन्तात् कोसलात् अजादाच्च अपत्ये ञङ् इत्यर्थः इति अस्ति के शब्दाः तत्र सन्ति वृद्धसप्ञकशब्दाः वृद्धिर्यस्य अचामादेः तद्वृद्धम् इति वृद्धसप्ञकवर्णाः शब्दाः पुनः किमस्ति इदन्तः वृद्धसप्ञकः वृद्ध इत् इत्यदि ह्रस्व इकारान्त शब्दाः पुनः कोसल अजाद इति शब्दद्वयम् एतेभ्यः वृद्धश्च इच्च कोसलश्च अजादिश्च वृद्धेत् कोसल अजाद इति अजादाः इति किमस्ति वृद्धश्च इच्च कोसलश्च अजादिश्च वृद्धेत् कोसल अजादम् इति तस्मादिति यदि तत्र तस्मादिति वृद्धेत् कोसल अजादात् इति तर्हि के वृद्धसप्ञकशब्दाः पुनः किं किमस्ति इकारान्तशब्दः कोसलशब्दः अजातशब्दः एतेभ्यः किं भवति एतेभ्यः अपत्यार्थे क्षत्रियार्थे च मनोरमायाम् अर्थः अस्ति मनोरमां पश्यतु जनपद क्षत्रिय उभयवाचकात् अर्थात् जनपदार्थे तथा क्षत्रियार्थे च जनपद क्षत्रियोभयवाचकात् वृद्धसप्ञकात् उभयादपः जनपदवाचकात् भवति क्षत्रियवाचकात् वृद्धसप्ञकात् एकं वृद्धसप्ञकम् यस्य अस्ति तत् अर्थात् प्रथमवर्णः वृद्धिवर्णः यत्र भवति तत्र इदन्तात् इकारान्तशब्दात् कोसलात् पुनः अजादात् अजातशब्दः अजादात् च अपत्ये ञङ् इत्यर्थः ञङ् प्रत्ययः भवति इति तत्र टेक्स्ट् ग्रन्थे कौमुद्यां वृद्धात् इति शब्दः दत्तः वृद्धात् इति तर्हि तस्य उदाह्रियते इति शेषः अर्थात् वृद्धात् इत्यस्य उदाहरणानि इति वृद्धात् वृद्धात् इत्युक्ते सूत्रार्थः तु एवमेव मनोरमायां यदस्ति तत् सूत्रार्थं जनपदक्षत्रियोभयवाचकात् वृद्धसप्ञकात् इदन्तात् कोसलात् अजादात् च अपत्ये ञङ् इत्यर्थः ञङ् प्रत्यये तु य इति अवशिष्यते इदानीं वयम् एकैकम् उदाहरणं पश्यामः प्रथमम् उदाहरणमस्ति आम्बष्ठ्यः इति उदाहरणम् आम्बष्ठ्यः इति उदाहरणम् आम्बष्ठ्यः इत्युक्ते किं भवति अम्बष्ठः अम्बाम्बगोभूमि इति एकं सूत्रमस्ति अष्टमाध्यायस्य तृतीयपादे 97तमं सूत्रम् अम्बाम्बगोभूमि इत्यत्र अम्बष्ठशब्दः आम्बष्ठशब्दः च निष्पादितः पाणिनिना तत्र अम्बा इति शब्दात् स्था
इति एतद् भूत्वा अम्बष्ठ इति शब्दः आम्बशब्दात् स्था इति भूत्वा आम्बष्ठ इति तत्र ये निवासं कुर्वन्तः आम्बष्ठयः इति तत्र आम्बष्ठ इति राज्यमस्ति महाभारते युद्धे आम्बष्ठजनस्य राजा कौरवैः सह युद्धं कृतवान् अर्थात् तेषां पक्षतः कौरवैः सह नास्ति कौरवाणां पक्षे आसीत् इति उदीच्य इति देशे अस्ति तत् इदानीन्तन पञ्जाब मध्ये भवति चिनाब् तत्र भवति अम्बष्ठ शब्दः कश्चन जातिविशेषः अपि अस्ति पाणिनिकालीय भारतवर्षम् इति एकं पुस्तकमस्ति कदाचित् लैब्ररी मध्ये अस्ति चेत् स्वीकृत्य पठतु पाणिनिकालीन भारतवर्ष तत्र एतादृशविषये सर्वसूचनाः सन्ति अग्रे गच्छामः अम्बष्ठ शब्दः अम्बष्ठानां राजा अम्बष्ठानां राजा अथवा अम्बष्ठानाम् अपत्यम् इत्यर्थे च किं भवति आम्बष्ठ शब्दः मूलशब्दः अस्ति आम्बष्ठ वृद्धिः अस्ति खलु आदौ आम्बष्ठ तर्हि आम्बष्ठ शब्दात् अनेन सूत्रेण वृद्धे कोसला जाता ञङ् इति सूत्रेण ञङ् प्रत्ययः ञङ् प्रत्ययः भवति चेत् किं भवति आम्बष्ठ ञङ् ञकारस्य संज्ञालोपः ङकारस्य अनुबन्धलोपे य इति अवशिष्यते तर्हि आम्बष्ठ य यस्य इति च इति अकारलोपः आम्बष्ठ य आम्बष्ठ्य इति रूपं भवति सौवीरः सौवीर्यः सौवीर्यः इति सौवीरदेशः जनपदमस्ति सौवीरः सिन्धुनदीतीरे भवति तत् सौवीरदेशः सद्य तस्य रोडी इति एतस्य नगरस्य नाम इदानीं सौवीर्यदेशस्य पश्यामः तत्र पश्यतु तत्र कथं भवति मूलशब्दः अस्ति सौवीर सौवीर शब्दात् सौवीराणां राजा अथवा अपत्यं सौवीराणां राजा अपत्यं च इति अर्थे सौवीर शब्दात् ञङ् प्रत्ययः अनुबन्धलोपे य सौवीर य यस्य इति च इति अकारलोपः सौवीर य सौवीर्य इति भवति सौवीर्य सौवीर्य इति शब्दः भवति इत् इकारान्त शब्दस्य उदाहरणम् अस्ति द्वयम् आवन्त्यः इत्यपि अस्ति कौन्त्यः इत्यपि अस्ति अवन्ती इति राज्यम् अवन्ती अवन्ती ह्रस्वान्त शब्दः अवन्ती अवन्ती इति मध्यभारते अस्ति इदानीम् उज्जयिनी इति यदुच्यते तद् अवन्ती तस्य राजधानी अस्ति पुरातन इदानीम् उज्जयिनी इति वदति तद् वस्तुतः पुरातन अवन्ती राज्यस्य राजधानी अवन्ती सुन्दरी कथा इत्यादि पुस्तकमस्ति संस्कृते ग्रन्थस्य साहित्यमस्ति अवन्ती सुन्दरी कथा अवन्ती तर्हि अवन्ती तत्र अवन्तीनां कथं भवति अग्रे गच्छामः स्पष्टम् अवन्त्यः आवन्त्यः इति भवति अवन्तीनां राजा अथवा अवन्तीनां अपत्यम् इत्यर्थे अवन्ती शब्दात् अण् प्रत्ययः आदिवृद्धि तर्हि आण् भवति आण्
अण् प्रत्ययः भवति आ भवति आवन्ति आवन्ति अवन्ति ञङ् ञकार ङकारयोः लोपः अवन्ति य आदिवृद्धि आवन्ति यस्य च इति इकारलोपः आवन्त आवन्त्य इति शब्दः आवन्त्य अवन्ति जनपदस्य पार्श्वे एव अस्ति कुन्ति इति प्रदेशः पुरातनकाले तत्र अश्वो नाम नदी वहति स्म अश्वो नदी एतत् सर्वं कुन्तिराष्ट्रम् इति वदति ग्वालियर् पार्श्वे भवति तत् कुन्ति इति राज्यं तर्हि तत्र कुन्तिदेशस्य राजा कुन्तीनां राजा अपत्यं वा इत्यर्थे कुन्ति शब्दात् ञङ् प्रक्रिया समाना अवन्ति चेत् आदिवृद्धि कौन्ति या यस्य चेत् अकारलोपः कौन्त्य सुप्रत्यये रुक्ते विसर्गे कौन्त्यः कोसल शब्दात् कौसल्य इति शब्दः कोसल शब्दो देशे राजनि च उभयत्रापि अस्ति कोसल शब्दः तर्हि कोसल शब्दात् किं भवति एवमेव कोसलानां राजा कोसलानां राजा अपत्यं च इति कौसल्यः आदिवृद्धि या कौसल्य तदनन्तरं पुनः अन्तिमम् अस्ति अजादस्य अपत्यम् आजाद्यस्य अपत्यम् अजाद शब्दः अजाद्यः राजा अस्ति सः अजाद्य अजाद्यः इति शब्दः राजवाचकत्वमस्ति देशवाचकत्वे तु अजादानां राजा इति विग्रहः भवति तर्हि अजाद शब्दात् अजादस्य अपत्यम् इति अजाद इति आदिवृद्धि ञङ् आजाद य अजाद प्लस ञङ् अनुबन्धलोपः ञकार ङकारयोः लोपः अजाद य आजाद य यस्य च इति अकारलोपः आजाद य आजाद्य इति शब्दः आजाद्य इति शब्दः तत्र पश्यतु सर्वं तत्र अस्ति सौवीर्य इति आम्बष्ट सौवीर शब्दौ जनपद क्षत्रियो भयवाचकौ इदन्तोदाहरण सूचनमिदम् आवन्त्य इति अवन्ति शब्दो देशे राजनि च कौसल्य इति कोसल शब्दो देशे राजनि च अजादस्यापत्यमिति राजवाचकत्वे विग्रहोऽयं देशवाचकत्वे तु अजादानां राजा इति विग्रहः इति मनोरम स्पष्टमुक्तमस्ति मनोरमायाम् अग्रिमं सूत्रं प्रति गच्छामः कुरुनादिभ्यो ण्यः कुरुनादिभ्यो ण्यः कुरुनादिभ्यो ण्यः कुरु शब्दात् नकारादिभ्यश्च जनपद क्षत्रियवाचकेभ्यः अपत्ये राजनि च ण्यः स्यादित्यर्थः सूत्रार्थः स्पष्टः मनोरमाया सूत्रार्थः स्पष्टः इति आचार्यः कौमुद्यां तु किमपि न उक्तवान् परन्तु मनोरमायां स्पष्टरूपेण अर्थः तत्र प्रतिपादितः किमस्ति कुरुनादिभ्यः जनपद शब्दात् क्षत्रियाद् इति अनुवर्तते
जनपदशब्दात् क्षत्रियात् इति अनुवर्तते। तस्यापत्यं तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति सर्वं तत्र पूर्वोक्तप्रकारेण भवति। तत्र उच्यते, सूत्रार्थं पश्यतु, मनोरमायां पश्यतु। कुरुशब्दात् पुनः नकारादिभ्यश्च, नकारादारभ्यते इति नकारादि जनपदवाचकशब्दाः। ततः च जनपदक्षत्रियवाचकेभ्यः इत्युक्ते कुरुशब्दात् नकारादिभ्यश्च जनपदक्षत्रियवाचकेभ्यः अपत्ये राजनि च न्यः स्यात् इति उक्तम्। न्यः। एकनिमेषः, मह्यम् एका दूरवाणी भवति। तर्हि कुरुशब्दात् नकारादिभ्यश्च जनपदक्षत्रियवाचकेभ्यः राजनि च न्यः स्यात् इत्यर्थः। उदाहरणं कौरव्यः इति उदाहरणं। कौरव्यः इति भवति। कौरव्यः इत्युक्ते किमस्ति? कुरूणां राजा अथवा कुरूणाम् अपत्यं वा न्यप्रत्ययः विधेयांशः। न्यप्रत्ययः नकारः इत य इति अनुबन्धलोपे य इति अवशिष्यते। कुरूणां राजा इति कुरु य। ओर्गुणः इति सूत्रेण गुणः। कुरो य आदिवृद्धि। कौरो य अवादेशः वान्तोयि प्रत्यये अवादेशः। तर्हि कौरव्य कौरव्य। एवं नैषध्यः इति। नैषध्यः निषधस्य अपत्यं राजा वा इत्यर्थे निषधशब्दात् किं भवति? नैषथ आदिवृद्धि हो जाए। नैषथ य ऐसे चैत्य अकारलोपः नैषध्य इति रूपं भवति। नैषध्य। कुत्रचित् काव्येषु तत्र प्रयोगः दृश्यते। नैषधस्य सनैषधस्यार्थपतेः इति प्रयोगः दृश्यते। तत्र नैषधस्य इति प्रयोगः दृश्यते। नैषधस्य इति कश्चन प्रयोगः दृश्यते। तर्हि तत्र नैषध्यस्य इति भवितव्यं खलु इति प्रश्नः। नैषध्यस्य इति आवश्यकं खलु, कारणम् इदानीं वयं नैषध्य इति स्थापितवन्तः। तर्हि कुत्र कथं नैषधस्य अर्थपतेः इति कथम् अभवत् इति प्रश्नः। तस्य उत्तरं तत्र उक्तं। नैषधस्य अर्थपतेः इत्यादौ तु शैशिको अण्। शैशिकप्रकरणे यद् अण् अस्ति ततः तत्र तस्य इदम् इति सूत्रेण अण् प्रत्ययः भवति। अण् प्रत्ययान्तः शब्दः सः नैषधस्य तस्य इदम् इत्यर्थे। निषधस्य इदम् इत्यर्थे नैषधशब्दः अस्ति। तद्भिन्नप्रत्ययः। तत्र किं प्रत्ययः? का प्रत्ययः? तस्य इदम् इति अनेन शेषः। तस्य इदम् इति सूत्रेण शैक्षिकप्रकरणे तस्य इदम् इति सूत्रं भवति। शैक्षिकप्रकरणे
तेन तत्र किं भवति अण् प्रत्ययः भवति। अण् प्रत्ययः भवति चेत् तत्र किं भवति नैषथ इति शब्दः भवति। निषथ अण् तत्र आदिवृद्धि भूत्वा नैषथ अण् नैषथ इति तत्र रूपं भवति। तदेव स नैषधस्यार्थपदेः इति तत्र प्रयोगः दर्शितः। तत्र स नैषधस्य इति एवं भवति। यदा द्व्यच् इति अणोद्यचः इति सूत्रमस्ति, तत्र अणोद्यचः इति सूत्रेण प्राप्तस्य अन्यप्रत्ययस्य अपवादरूपम् अस्ति अन्य अण्। एतयोः अपवादमस्ति अनेन सूत्रेण ण्यप्रत्ययः। पुरुणादिभ्यो ण्यः इति सूत्रमत्र समाप्यते। न कौरव्यः नैषध्यः स नैषधस्यार्थपतेः इत्यादौ तु शैषिको अण्। अग्रिमं सूत्रं साल्वावयव प्रत्यग्रथकलकूटाश्मकादिन्य साल्वावयव प्रत्यग्रथ कलकूटाश्मकादिकाद इन्य सान्त्वावयव प्रत्यग्रथ कालकूटा अश्मकात् इति एकं पदम्। सर्वे विशिष्ट विचित्रपदानि सन्ति। साल्वावयव प्रत्यग्रथ कालकूटा अश्मकात् इन्य। तर्हि अत्र पश्यामः वयं तत्र किं किं भवति इति पश्यामः। साल्वः जनपदः तस्य अवयवाः इति साल्वावयवाः इति। साल्व नाम जनपदमस्ति। साल्व जनपदमस्ति। साल्व जनपदस्य इदानीं राजस्थानप्रदेशे भवति बक्कनीर् इति यत्र भवति तस्य समीपे अस्ति अयं राज्यं साल्वः इति साल्वराज्यं। तस्य भिन्न भिन्न अवयवाः सन्ति, अर्थात् प्रान्तप्रदेशाः अवयवप्रदेशाः। तदेव जन साल्व अवयव इति उच्यते। साल्वावयवः पश्यतु। उदुम्बरा स्थिलकला मद्रकारा युगन्धारा भूलिंगा शरदण्डाश्च साल्वावयव संज्ञिताः इति प्रसिद्धिः। एते सर्वे प्रदेशाः साल्वराज्यस्य अवयवप्रदेशाः। तस्मात् साल्वावयवः इति उच्यते। के उदुम्बर इति प्रदेशः, तिलखला इति प्रदेशः, मद्रकारा युगंधर भूलिंग शरदंड इति पंच प्रदेश। उदुम्बर तिलखला भद्रकारा युगंधर भूलिंग शरदंड इति षट् प्रदेशाः भवन्ति। एते सर्वे तु प्रदेशाः साल्वावयवाः इति उच्यते। साल्वावयवाः। तद्विहाय पुनः किं किं के प्रदेशाः किं किम् अस्ति? प्रत्यग्रथ इति शब्दः, तदनन्तरं पुनः कालकूट, तदनन्तरम् अश्मक। एते सर्वे एवमेव प्रदेशाः भवन्ति। तर्हि तस्मादपि एवमेवं भिन्न भिन्न प्रत्यग्रथराज्यस्य प्रत्यग्रथस्य पुत्रः अथवा प्रत्यग्रथस्य राजा इत्यादि अर्थे कलकूटस्य राजा इत्यादि अर्थे एवमेवं भवति। पञ्चालदेशः अस्ति। पञ्चालदेशः पञ्चालदेशे एव प्रत्यग्रथ इत्युच्यते। तस्यैव अपरनाम अस्ति प्रत्यग्रथ इति पञ्चालदेशस्य। कलकूट इति प्रदेशः अस्ति। कुलिन्द प्रदेशः, कुलिन्द तस्य पार्श्वे कुत्रचित् अस्ति कुलिन्दः इति, यमुनायाः पार्श्वे। कालकूट इति कालकूटमिषः अपि अस्ति, तद् भिन्नम्।
एतद् प्रदेशस्य नाम कळकूट इति प्रदेशः। कळकूटस्य राजा अथवा कळकूटस्य अपत्यम् इति काळकूट काळकूट। पुनः आश्मकी गोदावरी पार्श्वे अश्मकप्रदेशः। इदानीन्तन पैठण औरंगाबाद पार्श्वे यः पैठण इति प्रदेशः अस्ति तदस्ति वस्तुतः किम् अश्मकप्रदेशः। अश्मक। अस्तु, तर्हि इदानीम् एवम् अस्माभिः कृतं। तर्हि इदानीम् एकैकं शब्दं वयं पश्यामः, तत्र उदाहरणानि पश्यामः। अन्यः अपवादः, अत्र विधेयांशः इञ्।